ಸ್ನೇಹಿತರೆ ಎಲ್ಲರಿಗೂ ರಥಸಪ್ತಮಿ ಹಬ್ಬದ ಹಾರ್ದಿಕ ಶುಭಾಶಯಗಳು ನಾವಿಂದು ಈ ವಿಡಿಯೋದಲ್ಲಿ ಶ್ರೀ ಸೂರ್ಯ ಅಷ್ಟೋತ್ತರ ಶತನಾಮಾವಳಿಯನ್ನು ತಿಳಿದುಕೊಳ್ಳೋಣ ಓಂ ಅರುಣಾಯ ನಮಃ ಓಂ ಶರಣ್ಯಾಯ ನಮಃ ಓಂ ಕರುಣಾರಸ ಸಿಂಧವೇ ನಮಃ ಓಂ ಅಸಮಾನಬಲಾಯ ನಮಃ ॐ आर्तरक्षणाय नमः ॐ आदित्याय नमः ॐ आदिभूताय नमः ॐ अखिलागमवेदिने नमः ॐ अच्युताय नमः ॐ अखिलज्ञाय नमः ॐ अनन्ताय नमः ॐ इनाय नमः ॐ विश्वरूपाय नमः ॐ इद्याय नमः ॐ इन्द्राय नमः ॐ भानवे नमः ॐ इन्दिरामन्दिराय नमः ॐ वन्दनीयाय नमः ॐ ईशाय नमः ॐ सुप्रसन्नाय नमः ॐ सुशीलाय नमः ॐ सुवर्चसे नमः ॐ वसुप्रदाय नमः ॐ वसवे नमः ॐ वासुदेवाय नमः ॐ उज्ज्वलाय नमः ॐ उग्ररूपाय नमः ॐ ऊर्ध्वगाय नमः ॐ विवस्वते नमः ॐ उद्यत् किरणजालाय नमः ऋषिकेशाय नमः ॐजस्वलाय नमः ॐ वीर्याय नमः ॐ निर्जराय नमः ॐ जयाय नमः ॐ ऊरुद्वयाभावरूपाय नमः ॐ युक्तासारथये नमः ॐ ऋषिवन्द्याय नमः ॐ ऋगप्रथे नमः ऋक्षचक्राय नमः ऋजुस्वभावचित्ताय नमः ॐ नित्यस्तुताय नमः ॐ ऋकारमातृकावर्णरूपाय नमः ॐ उज्ज्वलतेजसे नमः ॐ वृक्षाधिनाथमित्राय नमः ॐ पुष्कराक्षाय नमः ॐ लुप्तदन्ताय नमः ॐ शान्ताय नमः ॐ कान्तिदाय नमः ॐ घनाय नमः ॐ कनक्कनकभूषाय नमः ॐ खद्योताय नमः ॐ लुनिताखखिलदैत्याय नमः ॐ सत्यानन्दस्वरूपिणे नमः ॐ अपवर्गप्रदाय नमः ॐ आर्तशरण्याय नमः ॐ एकाकिने नमः ॐ भागवते नमः ॐ सृष्टिस्थित्यङ्क्तकारिणे नमः ॐ गुणात्मने नमः ॐ घृणीभृते नमः ॐ बृहते नमः ॐ ब्रह्मणे नमः ॐ ऐश्वर्यदाय नमः ॐ शर्वाय नमः ॐ हरिद्वश्वाय नमः ॐ शौरये नमः ॐ दशदिक्सम्प्रकाशाय नमः ॐ भक्तवश्याय नमः ॐ ओजस्कराय नमः ॐ जैने नमः ॐ जगदानन्दहेतवे नमः ॐ जन्ममृत्युजराव्याधिवर्जिताय नमः ॐ औन्नत्यपदसञ्चाररतस्थाय नमः ॐ असुरारहे नमः ॐ कमनीयकण्ठाय नमः ॐ अफ्जलवल्लभाय नमः ॐ अन्तर्बहिःप्रकाशाय नमः ॐ अचिन्त्याय नमः ॐ आत्मरूपिणे नमः ॐ अच्युताय नमः ॐ अमरेशाय नमः ॐ परस्मै ज्योतिषे नमः ॐ अहस्कराय नमः ॐ रवहे नमः ॐ हरये नमः ॐ परमात्मने नमः ॐ तरुणाय नमः ॐ वरेण्याय नमः ॐ ग्रहाणां पतये नमः ॐ भास्कराय नमः ॐ आदिमध्यान्तरहिताय नमः ॐ सौख्यप्रदाय नमः ॐ सकलगताम्पतये नमः ॐ सूर्याय नमः ॐ कवये नमः ॐ नारायणाय नमः ॐ परेशाय नमः ॐ तेजोरूपाय नमः ॐ श्री हिरण्यगर्भाय नमः ॐ ह्रीं सम्पत्कराय नमः ॐ ऐं निष्टार्थदाय नमः ॐ अश्रुप्रसन्नाय नमः ॐ श्रीमते नमः ॐ श्रेयसे नमः ॐ भक्तकोटिसौख्यप्रदायिने नमः ॐ निखिलागमवेद्याय नमः ಓಂ ನಿತ್ಯಾನಂದಾಯ ನಮಃ ಓಂ ಶ್ರೀ ಸೂರ್ಯನಾರಾಯಣ ಸ್ವಾಮಿನೇ ನಮಃ ಶ್ರೀ ಸೂರ್ಯ ಅಷ್ಟೋತ್ತರ ಶತನಾಮಾವಳಿ ಸಂಪೂರ್ಣ ಸ್ನೇಹಿತರೆ ನಿಮಗೆಲ್ಲ ಈ ವಿಡಿಯೋ ಇಷ್ಟವಾಗಿದ್ದರೆ ದಯವಿಟ್ಟು ಲೈಕ್ ಮಾಡಿ ನಿಮ್ಮ ಫ್ರೆಂಡ್ಸ್ ಹಾಗೂ ಫ್ಯಾಮಿಲಿ ಜೊತೆ ಶೇರ್ ಮಾಡೋದನ್ನು ಮರಿಬೇಡಿ ನೀವಿನ್ನೂ ನನ್ನ ಚಾನಲ್ಗೆ ಸಬ್ಸ್ಕ್ರೈಬ್ ಆಗದಿದ್ದರೆ ದಯವಿಟ್ಟು ಸಬ್ಸ್ಕ್ರೈಬ್ ಆಗಿ ಹಾಗೆ ಬೆಲ್ಲೈಕನ್ನ ಕ್ಲಿಕ್ ಮಾಡಿ ಎಲ್ಲರಿಗೂ ಧನ್ಯವಾದಗಳು